श्रीगुरुभ्यो नमः। आचार्यमतपाथोधौ बालानपि निनीशतां धीमतां कोऽपि गोपालपोतः पोत इवास्तु नः। मानमेयोदयस्य अनुपलब्धिपरिच्छेदं पठन्तः स्मः वयं। ह्यः अस्माभिः किम् अधिगतम् इति संक्षेपेण स्मारयामि। अनुपलब्धिः षष्ठं प्रमाणम् इति व्यवह्रियते। यतः अनुपलब्धिः नाम उपलब्ध्यभावः, अतः इदम् अभावप्रमाणम् इत्यपि व्यवह्रियते। अत्र प्रमाणम् अपि अभावात्मकम्। एतादृशप्रमाणजन्यज्ञानविषयः इत्युक्ते अभावप्रमाणस्य प्रमेयम् अपि अभावात्मकम् इति अस्माभिः ज्ञातम्। उपलब्धिः इत्युक्ते ज्ञानम्, अनुपलब्धिः इत्युक्ते ज्ञानाभावः। अनुपलब्धिप्रमाणेन अभावो ज्ञायते इत्युक्ते ज्ञानाभावरूपप्रमाणेन अभावो ज्ञायते इत्यर्थः। किन्तु अनुपलब्धिमात्रम् अभावज्ञानं प्रति कारणं न, किन्तु योग्यतानुपलब्धिः अभावं गृह्णाति इति वक्तव्यम्। तत्रापि योग्यता निश्चयः अपेक्षितः, अनुपलब्धिस्तु स्वरूपेण कारणम् इत्यपि विवेकः अपेक्षितः। योग्यता निश्चयार्थम् अस्माभिः प्रयासः क्रियते। का नाम योग्यता इत्यपि ह्यः अस्माभिः चिन्तितम्। विषयं तदधीनाः ये सन्निकर्षादयः ताञ्च विना अन्या सर्वापि सामग्री अस्ति इति निर्णयः अपेक्षितः। योग्यता निर्णयः अपेक्षितः इत्यस्य कोऽर्थः? विषयं तदधीन सन्निकर्षादिकान् विना सकल सामग्री संपत्तिः वर्तते। सा सामग्री संपत् योग्यता इत्युच्यते। योग्यतायाः निर्णयः अपेक्षितः। तदर्थमेव सूक्ष्म वस्तु ग्रहणार्थं नेत्ररश्मयः अस्माभिः तत्र प्रेर्यन्ते इति उक्तं। सूक्ष्मबोधक नेत्रांशु संपादार्थं प्रयत्यते। इदं ज्ञातम्। अन्यत् किं ज्ञातम् इत्युक्ते योग्यता निश्चयः यदि भ्रमात्मकः, तर्हि तादृश योग्यता निश्चय सहकृत अनुपलब्धि प्रमाणेन यः निश्चयो जायते अभाव विषयकः सोऽपि भ्रमात्मकः। यदि योग्यता संदेहो वर्तते तर्हि अभाव विषये अपि संशयात्मकं ज्ञानमेव जायते। इदमपि अस्माभिः उदाहरण पुरस्सरं दृष्टमासीत्। तदनन्तरम् इदं ज्ञातम्, अनुपलम्भः द्विविधः। ज्ञानं यथा द्विविधं वर्तते तद्वत् ज्ञानस्य अभावोऽपि द्विविधः वर्तते। ज्ञानस्य द्वैविध्यं कथं? ज्ञानं द्विविधम्, अनुभवः स्मृतिश्च। तर्हि ज्ञानाभावः अनुपलम्भोऽपि द्विविधः। अनुभव अभावः स्मरणाभावश्चेति। अत्र अनुभवाभावः इति कथनीये प्रमाणाभावः इति उक्तम् अस्ति। अनुभवस्थाने प्रमाणम् इति पदं प्रयुक्तम् अस्ति। प्रमाणपदम् अनुभवपरम् इति ज्ञातव्यम्। तत्र प्रमाणाभावरूप अनुपलब्धि प्रमाणेन घटादि पदार्थानाम् अभावः कथं ज्ञायते इत्येतत्तु ह्यः अस्माभिः विस्तरेण चिन्तितम्। अद्य अस्माभिः क्व आरम्भः कर्तव्यः इत्युक्ते केचन अभावाः अनुमित्यभावरूप अनुपलब्धि प्रमाणेन वेद्यन्ते इति ज्ञातव्यम्। तदर्थम् उदाहरणं किञ्चित् चिन्तनीयमस्ति। पश्यन्तु, प्रमाणपञ्चकं यत्र वस्तुरूपे न दृश्यते तत्र अनुपलब्धि प्रमाणम्,
प्रत्यक्ष प्रमाणाभावः अनुपलब्धि प्रमाणं तेन च घटाभावः ज्ञायते इति अस्माभिः ज्ञातम्। इदानीम् अनुमित्यभाव रूप अनुपलब्धि प्रमाणेन अनुमेयस्य अभावः कथं ज्ञायते इति अद्य अस्माभिः एकम् अत्यन्तं विशिष्टं स्थलं ज्ञातव्यम् अस्ति। मनोरथमिश्राः इति केचन ग्रन्थकाराः सन्ति, तेषां नामैव श्रूयते, ग्रन्थस्तु अधुना न उपलभ्यते इति स्थितिः। तैः किञ्चिदेकम् उदाहरणमुक्तं, तद् उदाहरणं ज्ञातुम् इतः परं प्रयासः अस्माभिः क्रियते। पश्यन्तु, उदाहरणं सरलम् अस्ति, श्रद्धया शृण्वन्तु। सर्वैः अस्माभिः उलूकः ज्ञायते। उलूकः दिवाकाले रूपं न पश्यति। उलूकस्य दिवाकाले रूपदर्शन अभावः मया ज्ञातव्यः अस्ति इति स्थितिः। उलूकः दिवाकाले रूपं न पश्यति, रूपं न पश्यति, रूपदर्शनस्य अभावो मया ज्ञातव्यः अस्ति। प्रतियोगी रूपदर्शनम्, अभावः रूपदर्शनाभावः इति सम्यक् चिन्तयन्तु। अत्र केन प्रमाणेन अयम् अभावः ज्ञातुं शक्यते इत्युक्ते अनुमित्यभाव रूप अनुपलब्धि प्रमाणेन अयम् अभावो ज्ञायते इति मनोरथमिश्राः उदाहरन्ति। कथमित्युक्ते प्रथमतः इदं चिन्तयन्तु, उलूकः रूपं पश्यति इति मया ज्ञातव्यं चेत् का तत्र प्रक्रिया? रूपदर्शनं, परकीयं रूपदर्शनम्, अन्यः रूपं पश्यति न वा इति मया कथं ज्ञातुं शक्यते? पश्यन्तु, मीमांसकानां तावत् मते स्वकीयं ज्ञानमपि अतीन्द्रियम्। इदं तु स्मर्तव्यं, ज्ञानस्य अतीन्द्रियत्वं मीमांसकैः स्वीक्रियते। तर्हि मदीयं रूपदर्शनमपि मया प्रत्यक्षप्रमाणेन ज्ञातुं न शक्यते, अनुमानादिना ज्ञातव्यं। किमुत परकीयं रूपदर्शनं? परः रूपं पश्यति न वा इति मया कथं वा ज्ञातुं शक्यते इत्युक्ते अनुमानेन ज्ञातुं शक्यते। कथम् अनुमानेन ज्ञातुं शक्यते इत्युक्ते चेष्टादिलिङ्गेन ज्ञातुं शक्यते। पश्यन्तु, कक्षा काचित् चलति, अध्यापकः पाठयन् अस्ति, छात्राः पुरतः उपविश्य शृण्वन्ति। छात्राः किमपि अवगच्छन्ति न वा इति अध्यापकेन कथं ज्ञातव्यं? परकीयं ज्ञानं तु अस्य प्रत्यक्षं नास्ति अध्यापकस्य। तर्हि अध्यापकः अनुमानमेव खलु करोति। मुखचलनादिकं दृष्ट्वा, चेष्टादिकं दृष्ट्वा अनुमानं करोति। अयं पुरतः विद्यमानश्छात्रः मदुक्तम् अवगच्छन् अस्ति इति वा अनुमानं करोति, न अवगच्छति इति वा अनुमानं करोति। चेष्टालिङ्गकम् इदम् अनुमानम्। तद्वत् उलूकः रात्रौ रूपं पश्यति, उलूकस्य रात्रौ रूपदर्शनं वर्तते इति मया कथं ज्ञातव्यं? चेष्टालिङ्गक अनुमानेन ज्ञातव्यम् इति स्थितिः। तर्हि चेष्टालिङ्गकम् अनुमानं प्रवर्तते चेत् रूपदर्शनविषयिणी अनुमितिः जायते इति स्थितिः। किन्तु इदानीं दिवाकाले सः रूपं न पश्यति इति मया ज्ञातव्यं चेत् तत्र किम् अपेक्षितं? रूपदर्शन विषयक अनुमित्यनुपलब्धिर् अनुमित्यभावः अपेक्षितः, अनुमित्यात्मक उपलब्धेः अभावः अपेक्षितः। किञ्चित् मया परिष्कर्तव्यमस्ति। इदानीं मया स्मृतं, मया प्रायः द्विवारं त्रिवारम् अनुमित्यभावरूप अनुपलब्धि प्रमाणेन इति उक्तं चेत् सम्यक् उक्तमस्ति। अनुमितिरूप अनुपलब्ध्या इति यदि उक्तं तर्हि तद् दुष्टमस्ति। अनुमितेः अभावः इति मम विवक्षितम्। अनुमित्यभाव रूप अनुपलब्धि प्रमाणेन रूपदर्शनस्य अभावः मया ज्ञातुं शक्यते इति स्थितिः। पश्यन्तु, इदानीं पङ्क्तिं पठित्वा अत्र अर्थं वदामि। सरलः विचारः। ह्यः अस्माभिः किं पठितमिति किञ्चित् प्राक्तनां पङ्क्तिमपि पठित्वा अग्रे गच्छामि। अनुपलम्भस्तु द्विविधः, प्रमाणाभावरूपः स्मरणाभावरूपश्च। तत्र प्रत्यक्ष प्रमाणाभावरूपात् अनुपलम्भात् घटाद्यभावज्ञानम् उक्तम्। एवं अनुमानगम्य अर्थानाम् अभावग्रहणे योग्य अनुमान अनुदयः बोधको द्रष्टव्यः। अनुमानगम्याः ये अर्थाः सन्ति तेषाम् अभावः मया ज्ञातव्यः चेत् तत्र किं प्रमाणं भवति?
योग्य अनुमित्यनुदयः योग्य अनुमान अनुदयः योग्या अनुमित्यनुपलब्धिः अनुमिति रूप उपलब्धेरभावः विवक्षितः अस्ति। पश्यन्तु उदाहरणं किं यथा रूपदर्शनबोधकस्य चेष्टालिङ्गक अनुमानस्य अनुत्पत्तिः उलूकस्य दिवा रूपदर्शन अभावं बोधयति इत्युक्तं मनोरथमिश्रैः। रूपदर्शनं प्रथमतः कथं ज्ञायते? चेष्टालिङ्गक अनुमानेन ज्ञायते। चेष्टाम् अवलोक्य रूपं पश्यति इति अनुमातुं शक्यते इति स्थितिः। तर्हि रूपदर्शनबोधकं किं? चेष्टालिङ्गकम् अनुमानम्। इदानीम् अनुमानगम्यः अयमर्थः, रूपदर्शनमिति अनुमानगम्यः अर्थः। तस्य अभावः मया ज्ञातव्यः चेत् योग्य अनुमान अनुदयः अपेक्षितः। तदेव अत्र वदन्ति उलूकस्य दिवा रूपदर्शनाभावः कथं ज्ञातुं शक्यते? चेष्टालिङ्गक अनुमानस्य योग्यः अनुदयः अपेक्षितः इति अस्य विशिष्टम् उदाहरणं मनोरथमिश्रैः स्वीये ग्रन्थे प्रदत्तम् अस्ति। यथा रूपदर्शनबोधकस्य चेष्टालिङ्गक अनुमानस्य अनुत्पत्तिः उलूकस्य दिवा रूपदर्शनाभावं बोधयति इत्युक्तं मनोरथमिश्रैः एवम् अन्यप्रमाणेष्वपि इति। उदाहरणार्थं तत्र उपपाद्य ज्ञानम् अस्ति चेत् उपपादकं कल्पयितुं शक्यते। उपपाद्य ज्ञानस्य अभावेन उपपादक कल्पनस्य अभावः इत्यपि अर्थापत्ति प्रमाणस्थले तत्र विवक्षितम् अस्ति। तस्य उदाहरणानि तु ग्रन्थकारेण न प्रदत्तानि सन्ति, एवम् अन्येष्वपि प्रमाणेषु द्रष्टव्यम् इत्येतावदेव उक्तम्। इदं जातं किं? प्रमाणाभावरूप अनुपलब्धि प्रमाणेन कथं घटपटादीनाम् अभावः ज्ञातुं शक्यते इत्यस्य स्थलम्। इतः परं स्मरणाभावरूपा अनुपलब्धिः। पश्यन्तु, यद्यपि कदाचित् इदं पदं प्रथमतः एव अस्माभिः श्रुतं स्यात्, स्मरणाभावेनापि अभावः ज्ञातुं शक्यते, किन्तु इदम् अत्यन्तं लौकिकं स्थलं। दैनन्दिनव्यवहारे बहुधा अनेनैव प्रमाणेन अस्माभिः कस्यचित् अभावः ज्ञायते इति ज्ञातव्यम्। मीमांसकानां विशेषेण स्मरणाभावरूप अनुपलब्धि प्रमाणे महान् आग्रहोऽपि वर्तते। वेदस्य अपौरुषेयत्वम् अनेन प्रमाणेन साधयितुम् इच्छन्ति मीमांसकाः इति कृत्वा। पश्यन्तु, उदाहरणं वदामि, अत्यन्तं सरलम् अस्ति। प्रातःकाले कश्चित् कार्यक्रमः आसीत्, बहवः जनाः तत्र सम्मिलिताः आसन्, अहं तत्र गतवान् आसम्, बहुभिः सह भाषणं कृत्वा प्रत्यागतः। सायंकाले देवदत्तः मम गृहं प्रति आगच्छति, मैत्रः मम गृहं प्रति आगच्छति। तं दृष्ट्वा अहं तं पृच्छामि, प्रातःकाले भवान् नासीत् किल तत्र इति। इदानीं पश्यन्तु, एतादृशं मम ज्ञानं वर्तते। मैत्रः प्रातःकाले कार्यक्रमे उपस्थितः नासीत् इति मम ज्ञानम् उत्पन्नम्। इदं ज्ञानं प्रमात्मकम् इति स्वीक्रियताम्। तर्हि एतादृशज्ञानं प्रति किं प्रमाणं? प्रातः तत्र मैत्रः नासीत् इति सायंकाले मम ज्ञानम् उत्पन्नं, प्रातः न उत्पन्नं, सायंकाले मम इदं ज्ञानम् उत्पन्नं। तर्हि एतादृशज्ञानं प्रति किं प्रमाणम् इत्युक्ते स्मरणाभावरूप अनुपलब्धिः तत्र प्रमाणं भवति इति प्रसिद्धं स्थलम्। अस्माभिः दैनन्दिनजीवनेपि एतादृशानि स्थलानि बहुवारम् अवलोकितानि सन्ति। ह्यः भवान् कक्ष्यां प्रति कुतो नागतः इति अध्यापकः पृच्छति। अध्यापकेन इदानीं ह्यः तु तद्विषये चिन्तापि नासीत्, अयमागतो न वा। यथा मया उक्तं, कार्यक्रमं प्रति अहं यदा गतवान् तदानीं तत्र मैत्रस्य अन्वेषणादिकं मया न कृतं। ये आसन् पुरतः दृष्टाः तैः सह सम्भाषणं कृतं, विशेषेण मैत्रस्य अन्वेषणं सर्वं न कृतं। किन्तु सायंकाले मैत्रं दृष्ट्वा मम एतादृशं ज्ञानं, प्रातःकाले मैत्रः नासीत् इति। इदं ज्ञानं केन प्रमाणेन उत्पन्नं? स्मरणाभावरूप अनुपलब्धि प्रमाणेन उत्पन्नम् इति अवश्यं स्वीकर्तव्यम् इति स्थितिः। किन्तु अत्र एकम् अवधेयम् अंशम् आलोचयामः। न स्मर्यते तस्मान् नासीत् इति एतावत् सुलभं नास्ति।
पूर्वोक्तरीत्या योग्यतानिश्चयः तत्र अपेक्षितः। तर्हि तत्र यदि योग्यता भ्रमः अस्ति तर्हि मम इदं ज्ञानं भ्रमात्मकमेव स्यात्। न स्मर्यते इत्येतावता नासीत् इति निश्चेतुं न शक्यते। स्मर्तव्यत्वे सति अस्मरणमेव तत्र अभावं बोधयति इति स्थितिः। स्मर्तव्यत्वे सति अस्मरणं यत् तदेव स्मरणाभावरूप अनुपलब्धि प्रमाणम् इति उच्यते। पश्यन्तु, वेदस्य अपौरुषेयत्वम् अपि मीमांसकैः इत्थमेव साध्यते। वेदस्य यदि कश्चित् कर्ता स्यात् तर्हि सः अवश्यं स्मर्तव्यः स्यात्। तस्मिन् कर्तरि अवश्यं स्मर्तव्यत्वमस्ति। अन्यस्य सर्वस्यापि कर्ता, सर्वस्यापि ग्रन्थस्य कर्ता स्मर्यते तर्हि वेदस्यापि कर्ता अवश्यं स्मर्तव्यः आसीत्। तर्हि स्मर्तव्यत्वे सति अस्मर्यमाणत्वं वर्तते खलु। इदमेव वेदस्य कर्ता नास्ति इत्यत्र प्रमाणं। स्मर्तव्यानुपलब्धिः इति मीमांसकानां प्राचीनग्रन्थेषु व्यवहारः वर्तते। पश्यन्तु, अहं पङ्क्तिं पठामि। उदाहरणम् अत्यन्तं सुलभं वर्तते। स्मरणाभावात् यथा, स्मरणाभावात् अभावविषयकं ज्ञानं जायते। स्मरणाभावः इति अनुपलब्धि प्रमाण विशेषः। यथा प्रातः इह मैत्रो नासीत् इति सायंकाले ज्ञानम्। इदम् अवश्यं ज्ञातव्यं। प्रातः काले एव चेत् नैयायिकाः कदाचित् वदेयुः प्रत्यक्ष प्रमाणेन अवगतम् इति। किन्तु सायंकाले नैयायिकानामपि एतादृशं ज्ञानं भवति किल। तत् केन प्रमाणेन इति नैयायिकान् पृच्छन्तु भवन्तः। तेषाम् इच्छा अस्तु वा मा वा अकामैरपि तैः एतादृशस्थले अनुपलब्धि प्रमाणेन एव सायंकाले एतादृशं ज्ञानं जायते इति बलात् अङ्गीकर्तव्यम् आपतति। पश्यन्तु, यथा प्रातः इह मैत्रो नासीत् इति सायंकाले ज्ञानम्। तत्र हि प्रातःकाल विशिष्टमैत्रस्य सायंकाले दर्शनयोग्यत्व अभावात् स्मरणयोग्यत्वे सति अस्मरणमेव तदानीं प्रातःकाल विशिष्टमैत्राभावस्य बोधकम् आश्रीयते इति। इदानीं पश्यन्तु, नैयायिकाः किं वदेयुः इत्युक्ते, नैयायिकानां मते अनुपलब्धिः अभावग्रहणे प्रमाणं नास्ति। अनुपलब्धिः अपेक्षिता, किन्तु अनुपलब्धेः पृथक् करणत्वं, पृथक् प्रमाणत्वं नास्ति इत्येव ते वदन्ति। पश्यन्तु, मया ह्यः अपि उक्तं, नैयायिकानां मीमांसकानां च इन्द्रियमप्यपेक्षितं, योग्यानुपलब्धिरप्यपेक्षिता, किन्तु करणत्वं कुत्र? इन्द्रियस्य अभावग्रहणं प्रति करणत्वं वा अनुपलब्धेः करणत्वं वा इत्येव विवादः वर्तते। तर्हि एतादृशस्थले नैयायिकाः किं वदन्ति? अभावस्य प्रत्यक्षादिगम्यत्वं स्वीकुर्वन्ति, अनुपलब्धिगम्यत्वं न सम्मन्यन्ते। तार्किकाणाम् अनुपलब्धि प्रमाणेन अभावो गम्यते इत्यस्मिन् अंशे सम्मतिः नास्ति। किं तर्हि वर्तते? विप्रतिपत्तिः वर्तते, विरुद्धं मतं वर्तते। ते किं वदन्ति? प्रत्यक्ष प्रमाणेन अभावः अवगम्यते। तर्हि तेषां पुरतः एतादृशं स्थलं प्रदर्शनीयं। सायंकाले यत् ज्ञानं प्रातःकाले मैत्रो नासीत् इदं प्रमात्मकं ज्ञानं सायंकाले यदि जायते तर्हि केन प्रमाणेन जायते इत्युक्ते, तैरपि अवश्यं स्मर्तव्यत्वे सति अस्मरणम् इति यत् अनुपलब्धि प्रमाणं, स्मरणाभावरूप अनुपलब्धि प्रमाणं, तेनैव इदं ज्ञानं जायते इति अवश्यं स्वीकर्तव्यम् इति उपदिशन्ति इमे ग्रन्थकाराः। पश्यन्तु, तार्किकास्तु अभावस्य प्रत्यक्षादिगम्यत्वम् आचक्षाणाः अनुपलम्भगम्यतां न सम्मन्यन्ते। तेषां तत्र सम्मतिर्नास्ति, विमतिः वर्तते, विप्रतिपत्तिः वर्तते। प्रत्यक्ष प्रमाणगम्यत्वम् अभावस्य चिन्तयन्ति ते। तदयुक्तम् इति मीमांसकाः वयं वदामः। तत् अयुक्तम्। किमर्थं? तेऽपि हि सायंकाले प्रातःकालीन अभावज्ञानस्य इन्द्रियजन्यत्वाभावात् उक्तप्रकारेण अनुपलम्भजत्वमेव बलादङ्गीकुर्वीरन्। तैरपि अवश्यम् इदमेव अङ्गीकर्तव्यम्। अन्यत् इन्द्रियप्रमाणेन प्रातःकाले मैत्रो नासीत् इति सायंकाले यत् ज्ञानं प्रमात्मकं, तस्य इन्द्रियजन्यत्वं तैरपि न स्वीकर्तुं शक्यते। तर्हि बलात् अनुपलब्धि प्रमाणेन एव एतादृशं प्रमात्मकं ज्ञानं जायते इति तैर्वक्तव्यम्। तत्र नैयायिकाः प्रश्नं कर्तुं शक्नुवन्ति। कः प्रश्नः इत्युक्ते, इदम् अनुमानेन मया ज्ञातुं शक्यते,
इति तार्किकाः वदेयुः। अनुमान स्मरणाभाव लिंगक अनुमानेन प्रातः काले मैत्रो नासीत् इति मया ज्ञातुं शक्यते। प्रातः काले मैत्रस्य अभावः अनुमीयते मया इति तार्किकः वदेत्। अनुमीयते इत्युक्ते तत्र किं लिंगं? स्मरणाभावः लिंगम् इति वदेयुः। किन्तु तत्र कश्चित् क्लेशः अस्ति। यथा मया उक्तं स्मरणाभावः इति अत्यन्तं व्यभिचरितं लिंगं, न स्मर्यते तस्मात् नास्ति इति न निश्चेतुं शक्यते। कदाचित् प्रातः काले सभायां मैत्रः आसीत्, मम तत्र चक्षुस्सन्निकर्षो न जातः, अतः मैत्रज्ञानं न जातं, मैत्रानुभवः न जातः, तद्विषयक संस्कारः न उत्पन्नः। तर्हि मैत्र विषयक संस्कारो नास्ति इति कृत्वा मम भ्रमः भवितुमर्हति खलु। तर्हि स्मरणं नास्ति इत्येतावता मैत्रो नासीत् प्रातः काले इति कथं ज्ञातुं शक्यते? स्मरणाभावः व्यभिचरितं लिंगं वर्तते इति स्थितिः। किञ्च स्मरणाभाव लिंगक अनुमानेन प्रातः काले मैत्रो नासीत् इति अनुमातुं शक्यते इति तार्किकाः यदि वदेयुः, तर्हि अन्यः अपि एकः दोषः तत्र वर्तते। कः दोषः इत्युक्ते पश्यन्तु, स्मरणाभावः लिंगं किल, तर्हि स्मरणाभावः ज्ञातव्यः, लिंगज्ञानमपेक्षितं, पक्षे हेतुः वर्तते। तर्हि स्मरणाभाव लिंगकम् अनुमानं यदि मया प्रणीयते नैयायिकेन, तर्हि स्मरणाभावः प्रथमतः कथं ज्ञातः इति पृच्छामि। एतादृश प्रश्नस्य आशयः कः इत्युक्ते, पूर्वोक्तरीत्या मीमांसकानां मते ज्ञानम् अतीन्द्रियं। तर्हि स्मरणाभावः कथं ज्ञातव्यः इत्युक्ते अन्येन केनचित् प्रमाणेन ज्ञातव्यः, प्रत्यक्षप्रमाणेन न अवगन्तुं शक्यते इत्याशयेन मीमांसको वदति स्मरणाभावः लिङ्गम् इति त्वया उच्यते, किन्तु स्मरणाभावः ज्ञातुमेव न शक्यते किल इत्युक्ते नैयायिकास्तत्र उत्तरं वदन्ति, स्मरणाभावः ज्ञातुं न शक्यते इति कथं त्वया वक्तुं शक्यते? येन इन्द्रियेण या व्यक्तिः गृह्यते तेनैव तदभावोऽपि गृह्यते इति अस्ति खलु मम मतं। तर्हि स्मरणं येन इन्द्रियेण गृह्यते, स्मरणाभावोऽपि तेनैव इन्द्रियेण गृह्यते इति मया सम्यक् सरलया रीत्या वक्तुं शक्यते। स्मरणं केन प्रमाणेन केन इन्द्रियेण गृह्यते? स्मरणम् इत्युक्ते ज्ञानं। ज्ञानं केन इन्द्रियेण गृह्यते इति नैयायिकाः वदन्ति, मनोरूप इन्द्रियेण मनसा ज्ञानं गृह्यते इति ते वदन्ति। स्मरणं कथं गृह्यते? मनसा गृह्यते। तर्हि येन इन्द्रियेण यद् गृह्यते तदभावोऽपि तेनैव इन्द्रियेण गृह्यते। तर्हि स्मरणं यदि मनसा गृह्यते तर्हि स्मरणाभावोऽपि मनसा गृह्यते इति अहं वक्तुं शक्नोमि। स्मरणाभावरूपं लिङ्गं ज्ञातुमेव न शक्यते इति कथं मीमांसको भवान् वदेत्? मम मते तु स्मरणाभावः मनसा ग्रहीतुं शक्यते खलु इति नैयायिकाः तदुपरि वदेयुः। तत्र समाधानं मीमांसकैः वक्तव्यं। मीमांसकानां समाधानम् अत्यन्तं सरलं। स्मृत्यभावं मनोग्राह्यम् इति तार्किकाः इच्छन्ति, किन्तु तत् अयुक्तं। किमर्थं? वयं ज्ञान अप्रत्यक्षत्ववादिनः, ज्ञानस्य प्रत्यक्षत्वं नाङ्गीकर्तुं शक्यते। पश्यन्तु, इदानीं ज्ञानम् अतीन्द्रियं, ज्ञानस्य प्रत्यक्षत्वं नास्ति। वयं मीमांसकाः ज्ञान अप्रत्यक्षत्ववादिनः इति प्रतिज्ञामात्रं कृतम्। अस्य निरूपणम् अत्रापि युक्तयः वक्तव्याः खलु। सिद्धवत्कृत्य कथं वक्तुं शक्यते इत्युक्ते, अस्य प्रपञ्चनं प्रमेयभागे भविष्यति इति कृत्वा अत्र सिद्धवत्कृत्य मानमेयोदयकाराः निर्दिशन्ति यत् ज्ञानम् अप्रत्यक्षं, तर्हि स्मरणाभावोऽपि मनसा त्वया ग्रहीतुं न शक्यते। अतः अनुमानेन अहं प्रातः काले मैत्रो नासीत् इति जानामि इति तु नैयायिकमते अपि न सम्भवति इति आशयेन अग्रिमाः काश्चन पङ्क्तयः, केचन श्लोकाः प्रणीताः सन्ति। अभिप्रायः मया उक्तः। इदानीं पङ्क्तिं पठामः। पश्यन्तु, तार्किकास्तु अभावस्य प्रत्यक्षादिगम्यत्वम् आचक्षाणाः अनुपलम्भगम्यतां न सम्मन्यन्ते तदयुक्तं। तेऽपि हि सायंकाले प्रातःकालीन अभावज्ञानस्य इन्द्रियजन्यत्वाभावात् उक्तप्रकारेण अनुपलम्भजत्वमेव बलाद् अङ्गीकुर्वीरन्। ननु तत्र स्मरणाभावेन लिङ्गेन प्रातःकालीन अभावो अनुमीयते एव। मैवं स्मरणाभावस्य ज्ञातुम् अशक्यत्वात् इदं मीमांसको वदति, भोः स्मरणाभावः ज्ञातुं न शक्यते। स्मरणाभावः लिङ्गं चेत् लिङ्गज्ञानं खलु अपेक्षितं। तर्हि स्मरणाभावः ज्ञातव्यः, किन्तु स्मरणाभावः ज्ञातुं न शक्यते इति मीमांसकाः वदन्ति। तस्यैव इतः परं श्लोकरूपेण निरूपणम्।
स्मृत्य भावं मनोग्राह्यम् इच्छन्ति किल तार्किकाः तच्चायुक्तं वयं तावत् ज्ञानाप्रत्यक्षवादिनः। स्मृत्य भावं मनोग्राह्यम् इति तार्किकाः वदन्ति, किन्तु तत् अयुक्तं। किमर्थं? वयं मीमांसकाः भाट्टाः किं वदामः? ज्ञानस्य प्रत्यक्षत्वं न स्वीकुर्मः, वयं तु ज्ञान अप्रत्यक्षवादिनः। मनः प्रत्यक्षगम्यत्वं ज्ञानानां वारयामहे ततश्च तदभावोऽपि मनसा गृह्यते कथम् इति। येन इन्द्रियेण यद् गृह्यते तेनैव इन्द्रियेण तदभावः गृह्यते इति खलु त्वया उक्तं। तर्हि ज्ञानं स्मरणं मनसा गृह्यते चेत् स्मरणाभावः मनसा ग्रहीतुं शक्यते, किन्तु मया किमुक्तं? ज्ञानम् इन्द्रियेण नैव गृह्यते, तर्हि ज्ञानं मनसा न गृह्यते, तर्हि ज्ञानाभावोऽपि मनसा ग्रहीतुं न शक्यते इति आशयः। मनः प्रत्यक्षगम्यत्वं ज्ञानानां वारयामहे, न अङ्गीकुर्मः वयं, तत् खण्डयामः, प्रमेयप्रकरणे भविष्यति तत्। ततश्च तदभावोऽपि स्मृत्यभावोऽपि मनसा कथं वा ग्रहीतुं शक्यते? तर्हि लिङ्गं न गृहीतं चेत् अगृहीतेन लिङ्गेन किञ्चित् अनुमीयते वा? न अनुमातुं शक्यते इति स्थितिः। अतः अकामैरपि तार्किकैः एतादृशस्थले स्मरणाभावरूप अनुपलब्धिप्रमाणेन एव प्रातःकालीन अभावः मैत्रस्य गृह्यते इति स्वीकर्तव्यम् इति स्थितिः। इतः परम् अन्यः विचारः, समीचीनः विचारः। उदयनाचार्याणां कारिकाम् एकाम् उदाहृत्य अभावस्य प्रत्यक्षत्वम् अनुमातुं शक्यते इति केचन अनुमानप्रयोगाः सन्ति। इतः परं ग्रन्थे अत्यन्तं वस्तुतः विषयः अत्यन्तं सरलः एव वर्तते, किन्तु बहवः अनुमानप्रयोगाः सन्ति। तत्र क्रमेण केचन दोषाः अभिहिताः सन्ति। तर्हि हेत्वाभासप्रकरणं यैः सम्यक् गृहीतमस्ति तेषाम् अत्र कोऽपि क्लेशो न भविष्यति इति मम विश्वासः। के नैयायिकानां तर्कसङ्ग्रहस्थ हेत्वाभासप्रकरणं ज्ञायते चेदपि पर्याप्तमिति भावयामि। कश्चित् विशेषः अस्ति, मानमेयोदये तु तत्र पक्षाभासः, हेत्वभासः, दृष्टान्तानां दोषाः सर्वेपि सङ्कीर्तिताः सन्ति। तद्विषयकं किञ्चित् ज्ञानम् अस्ति चेत् इतः परम् अत्यन्तं सारल्येन उपपादनं भविष्यति। पश्यन्तु, अभावस्य प्रत्यक्षत्वम् अनुमातुं शक्यते इति प्रतिज्ञा मया क्रियते। तत्र अनुमानप्रयोगाः वक्ष्यन्ते, किन्तु तत् संग्राहकः कश्चित् श्लोकः न्यायकुसुमाञ्जलौ उदयनाचार्यैः प्रणीतः वर्तते, तमादौ पश्यामः। अनन्तरं श्लोकस्य व्याख्यानरूपेण अनुमानप्रयोगाः अस्माभिः परिशीलनीयाः भविष्यन्ति। पश्यामः। ननु अभावस्य प्रत्यक्षत्वम् अनुमिमीमहे, अभावस्य प्रत्यक्षत्वम् अनुमानेन जानीमः वयं। तदिदमुदितम् उदयनेन, उदयनाचार्येण इदम् उक्तं न्यायकुसुमाञ्जलौ। किमुक्तं? प्रतिपत्तेरापरोक्ष्यात् इन्द्रियस्यानुपक्षयात् अज्ञातकरणत्वाच्च भावावेशाच्च चेतसः इति चत्वारः हेतवः संगृहीताः सन्ति अस्यां कारिकायां। विस्तरेण एतदुपपादनम् अचिरादेव भविष्यति। आदौ संक्षेपेण अस्य श्लोकस्य अर्थं वदामि। अभावस्य प्रत्यक्षत्वम् अनुमानेन ज्ञातुं शक्यते, तदर्थं हेतवः केचन सन्ति। प्रतिपत्तेः आपरोक्ष्यात्, अभावविषयिणी या प्रतिपत्तिः, अभावविषयकः यः प्रत्ययः, अभावविषयकं यज्ञानं तत् अपरोक्षज्ञानं किल। तर्हि अपरोक्षज्ञानम्, अभावज्ञानं यदि अपरोक्षज्ञानं, तर्हि अपरोक्षज्ञानजनकं प्रमाणं किं? प्रत्यक्षप्रमाणं। तर्हि अभावः प्रत्यक्षप्रमाणेन अवगतः इति स्वीकर्तव्यम् इति आशयेन इदं लिखितं प्रतिपत्तेः आपरोक्ष्यात् इति। विस्तरेण इदम् अग्रे अचिरादेव आयाति। द्वितीयं वर्तते इन्द्रियस्य अनुपक्षयात्। तत्र अन्वयव्यतिरेकाभ्याम् इन्द्रियस्य अभावविषयकज्ञानं प्रति कारणत्वम् अस्ति इति अस्माभिरवगम्यते। कार्यकारणभावः इन्द्रियं तत्र अपेक्षितं। ह्यः अपि मया उक्तं, यस्य चक्षुरिन्द्रियं दुष्टं तस्य रूपं न दृश्यते, किन्तु तावता रूपं नास्ति इति सः वक्तुं शक्नोति वा? योग्यानुपलब्धिरपेक्षिता खलु। तत्र इन्द्रियस्य दोषः वर्तते,
अतः तस्य सन्निकर्षादिकं सम्यक् न जातं। विषयं विना अन्या सर्वापि सामग्री वर्तते, तथापि विषयोपलम्भः नास्ति चेदेव खलु योग्यता निश्चयः तत्र तादृशस्थले भवति इति ह्यः प्रतिपादितम्। अतः इन्द्रियस्य तत्र किञ्चित् कार्यं वर्तते, इन्द्रियेण तत्र किमपि कर्तव्यं वर्तते अभावज्ञान जननार्थम् इति तु ज्ञायते अस्माभिः इन्द्रियस्य अनुपक्षयात्। इदमपि किञ्चित् हेतुस्वरूपं परिष्कृत्य अनुमानप्रयोगः अग्रे भविष्यति। तृतीयं वर्तते अज्ञातकरणत्वाच्च। पश्यन्तु, ह्यः इदम् उक्तमासीत्, प्रत्यक्षप्रमाणं तादृशं वर्तते यत् स्वरूपेण ज्ञानं जनयति, अनुमानादिप्रमाणं सर्वं ज्ञानरूपम् इति वा उच्यताम्, अथवा व्याप्तिः अनुमानम् इत्युक्ते व्याप्तिज्ञानम् अपेक्षितं। ज्ञाता व्याप्तिः ज्ञाता सति अनुमितिं जनयति, सादृश्यज्ञानम् अपेक्षितं, पदज्ञानम् अपेक्षितम्, उपपाद्यज्ञानम् अपेक्षितं। तर्हि सर्वत्रापि करणं ज्ञानात्मकं वा वर्तते अथवा ज्ञातं सत् कारणं वा वर्तते इति स्थितिः। प्रत्यक्षं परं तथा न। प्रत्यक्ष ज्ञानं कीदृशं? ज्ञान अकरणक ज्ञानं प्रत्यक्षम् इति तार्किकैः लक्षणं कृतम् अस्ति। तत्र अनुमित्यादि प्रमाः याः वर्तन्ते तत्र करणत्वेन यद्वर्तते तत्सर्वं ज्ञानस्वरूपम् अथवा ज्ञातं सत्कारणम् इति व्यवहारः। किन्तु प्रत्यक्षमेकं वर्तते इन्द्रियं, यत् अज्ञातम् अपि फलं जनयति, स्वरूपेण कारणत्वम् इन्द्रियादेः वर्तते। तर्हि अत्रापि अज्ञातकरणत्वं वर्तते खलु। तर्हि किम् अभावस्य प्रत्यक्षत्वम् अनुमातुं शक्यते। एतद्विषये अपि अनुमानप्रयोगः अग्रे भविष्यति। भावावेशाच्च चेतसः इत्युक्ते पूर्वोक्तरीत्या चेतः मनः, चेतसः मनसः भावरूपकरणसहकारित्वं वर्तते इति। इदं तु तत्रैव अनुमानप्रयोगः यदा क्रियते तदानीम् एव अहम् उपपादयिष्यामि। तर्हि इदानीम् इयं कारिका किमर्थम् आरब्धा इत्युक्ते चत्वारः हेतवः क्रोडीकृताः सन्ति, सङ्गृहीताः सन्ति। कारिका कण्ठे अस्ति चेत् अस्माभिः स्मृत्वा वक्तुं शक्यते इत्याशयः। प्रतिपत्तेरापरोक्ष्यात्, इन्द्रियस्य अनुपक्षयात्, अज्ञातकरणत्वाच्च, भावावेशाच्च चेतसः इति तेषां श्लोकः इत्यादि। प्रयोगस्तु अनुमानप्रयोगः कथम् इति पश्यामः। सरलः विचारः अत्यन्तं। प्रयोगस्तु अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत्। अभावः इति पक्षः, प्रत्यक्षः इति साध्यनिर्देशः, प्रत्यक्षत्वं साध्यम्। अपरोक्षप्रतीतत्वात् इति हेतुनिर्देशः, अपरोक्षप्रतीतत्वं हेतुः। घटवत् इति दृष्टान्तनिर्देशः, घटः उदाहरणं दृष्टान्तः। घटे अपरोक्षप्रतीतत्वं वर्तते, प्रत्यक्षत्वं च वर्तते। तर्हि यत्र यत्र अपरोक्षप्रतीतत्वं घटपटादौ तत्र तत्र प्रत्यक्षत्वम् इति व्याप्तिः वर्तते। सा च व्याप्तिः येन ज्ञायते सः एतादृशम् अनुमानं कर्तुं शक्नोति। अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात्, यस्मात् अभावे अपरोक्षप्रतीतत्वम् अस्ति तस्मात् अभावे प्रत्यक्षत्वम् अस्ति, यथा घटस्य इति अनुमानस्य अस्य आशयः। पश्यन्तु, येषां तर्कसङ्ग्रहादिकं स्पष्टमस्ति तैः अत्र ईषदपि क्लेशः न अनुभूयेत इति भावयामि। अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत्। किमत्र चिन्तनीयं? साध्यं हेतुश्च दृष्टान्ते अस्ति न वा इति चिन्तनीयं, हेतुः पक्षे अस्ति न वा इति चिन्तनीयम्। एतत् सर्वम् अस्ति चेत् साध्यं पक्षे सिद्ध्यति इति आशयः। अभावस्य प्रत्यक्षत्वम् अनेन अनुमानेन सिद्ध्यति इति तार्किकाः वदन्ति। इदं कस्य विस्तरेण कथनमस्ति? प्रतिपत्तेरापरोक्षात् इत्यस्य वर्णनम्। अभावः प्रत्यक्षः अपरोक्षप्रतीतत्वात् घटवत् इति। इदं नैयायिकानाम् अनुमानम्। अत्र मीमांसकैः दोषः वक्तव्यः, अत्यन्तं सरलो दोषः। कः दोषः इत्युक्ते अयम् असिद्धो हेतुः, स्वरूपासिद्धिः अत्र दोषो वर्तते। पक्षे हेतुः भवेत्, पक्षे हेतुः नास्ति चेत् सः हेतुः स्वरूपासिद्धः इत्युच्यते। शब्दः नित्यः चाक्षुषत्वात् इति उदाहरणं। चाक्षुषत्वं शब्दे नास्त्येव, तर्हि कथं चाक्षुषत्वं शब्दस्य नित्यत्वं साधयितुं शक्नोति इति प्रश्नः। तद्वत् प्रकृते अपरोक्षप्रतीतत्वम् अभावे नास्त्येव भोः। पश्यन्तु, नास्त्येव इति कथनस्य कोऽभिप्रायः? नैयायिकमीमांसकयोः खलु इयं चर्चा। तर्हि नैयायिकः तार्किकः मीमांसकं प्रति एतादृशम् अनुमानप्रयोगं करोति। तर्हि मीमांसकस्य मते अयं हेतुः पक्षे अस्ति चेदेव इदं श्रुत्वा मीमांसकस्य ज्ञानम् उदीयात्। किन्तु मीमांसकस्य मते
अपरोक्ष प्रतीतत्वम् अभावे नास्त्येव तर्हि हेतुः पक्षे नास्ति स्वरूपा सिद्धिः इति दोषः स्वरूपा सिद्धः अयं हेतुः इति उच्यते। पश्यन्तु प्रयोगस्तु अभावः प्रत्यक्षः अपरोक्ष प्रतीतत्वात् घटवत् तत्र अभावस्य अपरोक्ष प्रतीतत्व अभावात् स्वरूपा सिद्धो हेतुः इति मीमांसकेन दोषाभिधानं कृतम्। नैयायिको वदति भो मम मते तु तत्र अपरोक्ष प्रतीतत्वमस्ति इत्युक्ते तं प्रति मीमांसकः उपदिशति भवतः सः भ्रमो वर्तते। तदेव अग्रे अस्ति किञ्चिदिव उपहासः वर्तते भूतलादेस्तु अपरोक्षत्वात् अभावस्यापि तत्त्वभ्रमः एव आयुष्मताम् आयुष्मतां तत्र भवतां तार्किकाणाम् अयमेकः भ्रमः वर्तते यत्र अभावो वर्तते भूतले तद् भूतलं खलु प्रत्यक्षं तर्हि भूतले विद्यमानं प्रत्यक्षत्वं भूतलनिष्ठ अभावेपि त्वया आरोप्य व्यवहारः क्रियते अभावोपि प्रत्यक्षः भवताम् अयं भ्रमः वर्तते भूतलादेस्तु अपरोक्षत्वात् अभावस्यापि तत्त्वभ्रम एव आयुष्मताम् इति। तर्हि एकः अनुमानप्रयोगः जातः। इतः परम् इन्द्रियस्य अनुपक्षयात् इति कारिकायाम् एकः अंशः आसीत् तत्र कः अनुमानप्रयोगः विवक्षितः इति पश्यामः। ननु अभावज्ञानं प्रत्यक्षम् अनुपक्षीण इन्द्रियजन्यत्वात् घटज्ञानवत् इति। अभावज्ञानं प्रत्यक्षज्ञानं कुतः अनुपक्षीण इन्द्रियजन्यत्वात् घटज्ञानवत् तदपि विशेषा सिद्धमत्रापि असिद्धिः वर्तते। पश्यन्तु अस्माकं मते इतः परं निरूपणं भविष्यति किमर्थम् अयं हेतुः असिद्धः इति आदौ वदामि। इन्द्रियजन्यत्वम् अभावज्ञानस्य नैव अङ्गीक्रियते। इन्द्रियमपेक्षितं किन्तु अभावज्ञानार्थम् अपेक्षितं वा न योग्यता निश्चयार्थं खलु इन्द्रियमपेक्षितं। तर्हि इन्द्रियं योग्यता निश्चयं जनयित्वा चरितार्थं वर्तते उपक्षीणं वर्तते ततः परम् इन्द्रियस्य किमपि कार्यं नास्ति इति स्थितिः। तर्हि अनुपक्षीण इन्द्रियजन्यत्वम् इति अभावज्ञाने नास्त्येव मम मते तर्हि अयमपि हेतुः असिद्धः इत्युच्यते। ननु अभावज्ञानं प्रत्यक्षम् अनुपक्षीण इन्द्रियजन्यत्वात् घटज्ञानवत् इति तदपि विशेषा सिद्धं यतः पश्यन्तु इतः परम् इन्द्रियस्य क्व अपेक्षा इति सम्यक् निरूप्यते। अयं विचारः सरलः श्लोकाः केचन सन्ति ते सरलाः सन्ति। पश्यन्तु पूर्वोक्तयोग्यता सिद्धौ उपक्षीणमिहेन्द्रियं ग्राह्याच्च अभावबोधार्थं योग्यता तार्किकैरपि। भोः इन्द्रियम् उपक्षीणं वर्तते इन्द्रियं चरितार्थं वर्तते इन्द्रियं कृतकृत्यं वर्तते इन्द्रियस्य यत् कर्तव्यमासीत् तत्तेन कृतं। किं कर्तव्यमासीत् योग्यता सिद्ध्यर्थं खलु इन्द्रियस्य अपेक्षा आसीत् तत्तेन कृतम् इतः परम् इन्द्रियस्य कार्यं नास्ति। पूर्वोक्त योग्यता सिद्धौ इह इन्द्रियम् उपक्षीणं। भोः योग्यता निश्चयः तार्किकाणाम् अपेक्षितो वा तेषामप्यपेक्षितः। ग्राह्या च अभावबोधार्थं योग्यता तार्किकैरपि योग्यता अवश्यं ग्राह्या अन्यथा अभावनिश्चयः न भवति। अतस्तैः किमुच्यते मीमांसकैः तु योग्यता स्वरूपम् अन्यादृशं वर्णितमस्ति। किं वर्णितम् इति स्मरन्तु विषयं तदधीनांश्च इन्द्रियसन्निकर्षादिकान् विना सकलापि सामग्री सम्पत्तिः खलु योग्यता इति मीमांसकैरुक्तम्। अयमेव अर्थः शब्दान्तरेण नैयायिको वदति। किं वदति घटो यदि भवेदत्र तर्हि दृश्येत भूमिवत् इति तर्कात्मना तेपि योग्यतामेव गृह्णते। कुत्र अनुपलम्भः योग्यः इत्युक्ते यत्र एतादृशं प्रसञ्जनं कर्तुं शक्यते। घटः यदि अत्र भवेत् तर्हि भूमिः यथा दृश्यते तद्वत् दृश्येत इति तर्कं कुर्वन्ति। एतादृश तर्कात्मना तेपि तार्किकाः अपि योग्यतां खलु निश्चिन्वन्ति। योग्यता निश्चयार्थम् एतादृशं तर्कं कुर्वन्ति। प्रतियोगि प्रसञ्जन तत्र परिभाषादिकं यैः पठितं तेषाम् इदं परिचितं स्यादिति भावयामि। घटो यदि भवेदत्र तर्हि दृश्येत भूमिवत् इति तर्कात्मना तेपि तार्किकाः अपि योग्यतामेव गृह्णते। इदानीम् अस्माकम् उपदेशः मया योग्यता निश्चयः एकः उक्तः भवता योग्यता निश्चयार्थं कश्चित् तर्कः प्रणीयते समानः अर्थः भोः केवलं पदभेदः वर्तते किञ्चित् उपदेशवद्वाक्यं वर्तते अत्र पश्यन्तु अस्ति चेदुपलभ्येत इत्यस्य कः अर्थः इति विचार्यताम्।
भवता एतादृशः तर्कः क्रियते खलु, अस्ति चेदुपलभ्येत इति तर्कः क्रियते। भोः अत्र कः अर्थः, किञ्चित् विचारं करोतु भवान्, अत्र विचार्यतां। किं विचार्यतां? घटात् अन्यः अत्र सर्वोऽपि ज्ञानहेतुः अभूत्। घटं विना अन्यत् सर्वं ज्ञानकारणं, सर्वापि ज्ञानजननानुकूला सामग्री वर्तते। केवलं घटः तदधीनं च नास्ति, अन्यत् सर्वं वर्तते। अत एव खलु घटाभावः तत्र अवगम्यते इति वक्तव्यम् इति स्थितिः। घटात् अन्यः अत्र सर्वोऽपि ज्ञानहेतुः अभूत् इत्येव तव वाक्यस्य अर्थः। अस्ति चेदुपलभ्येत इदं कदा वक्तुं शक्यते? अन्या सर्वापि सामग्री वर्तते इति कृत्वा खलु त्वया उच्यते। यद्यत्र घटः स्यात् तर्हि उपलभ्येत इदं कदा आपादयितुं शक्यते? विषयं घटादिकं तदधीनांश्च सन्निकर्षादिकान् विना अन्या सर्वापि सामग्री, अन्यः सर्वोऽपि ज्ञानहेतुः अस्ति इति एतावानेव तस्य अर्थः। मया अन्येन पदेन योग्यता निरूपिता, भवता अन्येन शब्देन योग्यता निरूपिता, अर्थस्तु समानः। अस्ति चेदुपलभ्येत इत्यस्य कोऽर्थः विचार्यताम्। घटादन्यो अन्यः अत्र सर्वोऽपि ज्ञानहेतुः अभूत् इति अयमेव अर्थः। तर्हि किं जातं? भवतः अनुमाने यः हेतुरुक्तः सः असिद्धः एव। अनुपक्षीण इन्द्रियजन्यत्वात् इति त्वया उक्तं खलु। तत्र इन्द्रियस्य तु अभावज्ञानजननीये अपेक्षा नास्त्येव। इन्द्रियस्य योग्यतानिश्चये एव उपक्षयो जातः वर्तते, चारितार्थ्यं जातं वर्तते इत्याशयः। इतः परं तृतीयम् अनुमानम् अज्ञानकरणत्वाच्च इति कारिकायामासीत्। तम् अधिकृत्य एकः अनुमानप्रयोगः पश्यन्तु। यत्पुनः अभावज्ञानं प्रत्यक्षम् अज्ञातकरणत्वात् घटादिज्ञानवत् तत् स्मृतौ अनैकान्तिकम्। तृतीयः अनुमानप्रयोगः अभावज्ञानं प्रत्यक्षम् अज्ञातकरणत्वात् इति यद्यपि अस्ति, किन्तु तस्य अर्थः अज्ञातकरणकत्वात्। अज्ञातं करणं यस्य ज्ञानस्य तज्ज्ञानम् अज्ञातकरणकम्, तस्मिन् वर्तते अज्ञानकरणकत्वं। तर्हि अभावज्ञाने अज्ञातकरणकत्वं वर्तते, तस्मात् प्रत्यक्षत्वं वर्तते। घटादिज्ञानवत् इति अनुमानप्रयोगः। अभावज्ञानं प्रत्यक्षम् अज्ञातकरणकत्वात् घटादिज्ञानवत् इति अनुमानप्रयोगः। घटादिज्ञाने अज्ञातकरणकत्वं वर्तते, प्रत्यक्षत्वं च वर्तते। तर्हि यत्र यत्र घटादिज्ञानेषु अज्ञातकरणकत्वं तत्र तत्र प्रत्यक्षत्वम् इति व्याप्तिरस्ति। तर्हि अभावज्ञाने अपि अज्ञातकरणकत्वं वर्तते। अनुपलब्धिस्तु ज्ञातव्या नास्ति, स्वरूपेण कारणमिति उक्तं। तर्हि अभावज्ञानं प्रत्यक्षम् अज्ञातकरणकत्वात् घटादिज्ञानवत् इति अनुमानप्रयोगः। अत्र व्यभिचारः अस्ति। स्मृतौ अनैकान्तिकं, स्मृतौ व्यभिचारः अस्ति। पश्यन्तु, स्मृतिः इति किञ्चित् ज्ञानं, स्मरणात्मकं ज्ञानं। स्मृतिं प्रति करणं किं? संस्कारः करणं। संस्कारः ज्ञातं सत्करणं वा? न, अज्ञातकरणकत्वं स्मृतौ वर्तते। अज्ञातं करणं स्मृतेः वर्तते। स्मृतिः अज्ञातकरणिका, स्मृतौ अज्ञानकरणकत्वं वर्तते, किन्तु स्मृतेः प्रत्यक्षत्वम् अस्ति वा? नास्ति। तर्हि प्रत्यक्षत्व अभावः स्मृतौ वर्तते, साध्यं स्मृतौ नास्ति, हेतुः स्मृतौ वर्तते इति व्यभिचारः। पश्यन्तु, व्यभिचारो नाम साध्याभाववद् वृत्तित्वं हेतोः। साध्यं यत्र नास्ति तत्र यदि हेतुः वर्तते तर्हि व्यभिचारः वर्तते इत्याशयः। तर्हि प्रकृतेपि तथा। स्मृतौ साध्यं नास्ति, स्मृतौ प्रत्यक्षत्वं नास्ति, किन्तु हेतुः वर्तते, अज्ञातकरणकत्वं वर्तते, अतः स्मृतौ व्यभिचारो भवति इत्याशयः। यत्पुनः अभावज्ञानं प्रत्यक्षम् अज्ञातकरणत्वात् घटादिज्ञानवत् इति तत् स्मृतौ अनैकान्तिकम् तदेव निरूपयन्ति। संस्कारो हि स्मृतौ हेतुः स चाज्ञातोऽवबोधकः अज्ञातकरणा अपि एवं स्मृतिः न अध्यक्षतां गता। संस्कारः स्मृतिं प्रति हेतुः कारणं, स च ज्ञातः सन् कारणं वा अज्ञातः कारणं वा? अज्ञातः अवबोधकः। तर्हि सा स्मृतिः कीदृशी जाता? अज्ञातकरणा स्मृतिः। अज्ञातं करणं यस्याः स्मृतेः सा स्मृतिः अज्ञातकरणा, किन्तु तावता प्रत्यक्षत्वमस्ति वा तस्याः? नास्ति। तदेव उक्तं संस्कारो हि स्मृतौ हेतुः स चाज्ञातोऽवबोधकः
अज्ञातकरणदाप्येवं स्मृतिर्नाध्यक्षताङ्गता स्मृतेः प्रत्यक्षत्वं नागतं तावता इदं जातम् इतः परं चतुर्थः अनुमानप्रयोगः भावावेशाच्च चेतसः इति आसीत् तद्विषये अनुमानप्रयोगः वर्तते यत् पुनः अभावज्ञानं भावरूपकरणाविष्टमनोजन्यं ज्ञानत्वात् ज्ञानान्तरवत् इति अनुपलम्भकरणकत्वं न युक्तम् इति अयम् अनुमानप्रयोगः किं करोति अनुपलब्धिकरणकत्वम् अभावज्ञानस्य नास्ति किन्तु किं वर्तते भावरूपकरण आविष्टमनोजन्यत्वं वर्तते सर्वस्यापि ज्ञानस्य मनोजन्यत्वं तु वर्तते किन्तु अत्र एकं विशेषणं दत्तं भावरूपं यत् करणम् इत्युक्ते इन्द्रियम् इन्द्रियमिति भावपदार्थः खलु अभावपदार्थस्तु न भावरूपं यत् करणम् इन्द्रियं तत् सहकृतमनोजन्यं भवति अभावज्ञानं किमर्थं ज्ञानत्वात् ज्ञानान्तरवत् इदानीं सर्वमपि ज्ञानं पश्यन्तु भावरूपकरणाविष्टमनोजन्यत्वं सर्वस्मिन् ज्ञाने वर्तते ज्ञानत्वं च वर्तते तर्हि यत्र यत्र ज्ञानत्वं घटपटादिज्ञानेषु तत्र भावरूपकरणाविष्टमनोजन्यत्वम् इति व्याप्तिरस्ति तर्हि प्रकृते अभावज्ञानेऽपि ज्ञानत्वमस्ति तर्हि किं साध्यमपि तत्र सिद्ध्येत् भावरूपकरणाविष्टमनोजन्यत्वं तत्र स्यात् अनुपलब्धिजन्यत्वं न स्यात् यतोहि अनुपलब्धिः इति त्वया ज्ञानाभावः इत्युच्यते खलु अभावरूपं करणमिति त्वया उच्यते तत्तु न अनेन अनुमानेन विरुद्धं भवेत् तत् इति आशयः यत् पुनः अभावज्ञानं भावरूपकरणाविष्टमनोजन्यं ज्ञानत्वात् ज्ञानान्तरवत् इति अनुपलम्भकरणकत्वं न युक्तम् इति तदपि न अत्र सत्प्रतिपक्षः क्रियते सत्प्रतिपक्षः नाम तादृशः एकः अन्यः हेतुः उच्यते यत्र विपरीतं साध्यं सिद्ध्यति पश्यन्तु तदपि न अभावज्ञानम् इन्द्रियेतरकरणकम् अभावज्ञानत्वात् अनुमेय अभावज्ञानवत् इत्यपि वक्तुं शक्यत्वात् एतादृशः प्रयोगः इत्युक्ते प्रतिबन्धी इत्युच्यते नैयायिकैः किञ्चित् अनुमानं कृतं स्वेष्टसिद्ध्यर्थं किन्तु मीमांसकैः प्रतिबन्धी दीयते विपरीतमेकम् अनुमानं क्रियते तत्र भवता यावत्पर्यन्तं दोषाभिधानं न क्रियते तावत्पर्यन्तं भवतः मतं न सिद्ध्यति इति आशयः पश्यन्तु मीमांसकैः किम् अनुमानं क्रियते अभावज्ञानम् इन्द्रियेतरकरणकम् इन्द्रियकरणकत्वस्य अभावः साध्यते अभावज्ञानम् इन्द्रियरूपकरणेन न जायते इति अनुमानं क्रियते किमर्थम् अभावज्ञानत्वात् अनुमेय अभावज्ञानवत् अनुमेय अभावज्ञानम् इत्युक्ते उलूकस्य रूपदर्शनं नास्ति इति तस्य तादृशं स्थलं स्वीकर्तव्यम् अनुमेय अभावज्ञाने अभावज्ञानत्वं वर्तते इन्द्रियेतरकरणकत्वं च वर्तते तर्हि तस्मिन् ज्ञाने मया व्याप्तिः गृहीता का व्याप्तिः यत्र अभावज्ञानत्वं तत्र इन्द्रियेतरकरणकत्वं तर्हि इन्द्रियकरणकत्वं नास्ति तर्हि प्रकृते घटाभावज्ञानमपि तथैव किम् अभावज्ञानत्वं तत्र वर्तते तर्हि इन्द्रियेतरकरणकत्वम् अपि तत्र अनुमातुं शक्यते इत्यपि वक्तुं शक्यत्वात् इति प्रतिबन्धी दीयते मिलित्वा पठामि कदाचित् स्पष्टं स्यात् इति चिन्त्यते यत् पुनः अभावज्ञानं भावरूपकरणाविष्टमनोजन्यं ज्ञानत्वात् ज्ञानान्तरवत् इति अनुपलम्भकरणकत्वं न युक्तमिति तदपि न अभावज्ञानम् इन्द्रियेतरकरणकम् अभावज्ञानत्वात् अनुमेयाभावज्ञानवत् इत्यपि वक्तुं शक्यत्वात् इदं जातम् इतः परं कुसुमाञ्जलिश्लोके ये हेतवः सङ्गृहीताः आसन् तत् उपजीव्य ये अनुमानप्रयोगाः ते दृष्टाः तेषां दुष्टत्वं च साधितम् इतः परम् अन्य प्रकारान्तरेण अनुमानप्रयोगं कुर्वन्ति तार्किकाः पश्यामः तत् यत्तु अभावज्ञानम् इन्द्रियकरणकम् इन्द्रियदोषेण दूष्यमाणत्वात् यथा चक्षुर्दोषेण दूष्यमाणं रूपज्ञानं चक्षुःकरणकं तदप्यसिद्धमेव अयं समीचीना एका युक्तिः नैयायिकेन आनीता किन्तु तस्याः खण्डनं मीमांसकैः कर्तव्यम् चक्षुषि दोषः अस्ति चेत् चक्षुर्जन्यज्ञानेऽपि दोषः स्यात् इत्युक्ते तज्ज्ञानमपि भ्रमात्मकं स्यात् चक्षुषि कश्चित् दोषः अस्ति चेत् इत्युक्ते पित्तरूपदोषः चक्षुषि वर्तते इति चिन्त्यताम्
तर्हि पीतशङ्खः इति भ्रमो भवति इत्युक्ते रूपविषये अयं भ्रमः। शङ्खे वस्तुतः श्वेतं रूपं वर्तते, किन्तु इदानीं पीतं रूपं दृश्यते। किमर्थम् इत्युक्ते चक्षुषि दोषः वर्तते। तर्हि इन्द्रियदोषेण दूष्यमाणत्वं वर्तते अस्मिन् ज्ञाने। इन्द्रिये दोषः अस्ति इति कृत्वा इन्द्रियजन्यज्ञाने अपि भ्रमत्वम् आयाति। तर्हि प्रकृतेपि तथैव इन्द्रिये कश्चित् दोषः अस्ति चेत् विद्यमानेऽपि घटे घटाभावः मया गृह्यते। किमर्थम्? इन्द्रिये दोषः अस्ति इति कृत्वा इति आशयेन एतादृशम् अनुमानं करोति। किन्तु अस्य समाधानम् अस्माभिः प्राक् एव उक्तमस्ति। योग्यता सन्देहः अस्ति चेत् अभावसन्देहो भवति, योग्यता भ्रमः अस्ति चेत् अभावभ्रमो भवति। इन्द्रियस्य कुत्र चारितार्थ्यं? योग्यता निश्चयं जनयितुमेव इन्द्रियम् अपेक्षितमस्ति, तत्र अभावेन सह तस्य कोऽपि सन्निकर्षः नास्ति एव इति पश्यामः। यत्तु अभावज्ञानम् इन्द्रियकरणकम्, इन्द्रियं करणं यस्य ज्ञानस्य तज्ज्ञानम् इन्द्रियकरणकम्। तर्हि अभावज्ञाने इन्द्रियकरणकत्वं साधयितुम् अयम् अनुमानप्रयोगः कृतः अस्ति। यत्तु अभावज्ञानम् इन्द्रियकरणकं, हेतुः कः? इन्द्रियदोषेण दूष्यमाणत्वात् अभावज्ञाने अपि दूष्यमाणत्वं वर्तते, इन्द्रियदोषेण दूष्यमाणत्वं वर्तते। इदम् अन्यत्र दृष्टमस्ति वा? दृष्टमस्ति। यथा चक्षुर्दोषेण दूष्यमाणं रूपज्ञानं चक्षुः करणकम्, तर्हि प्रकृतेऽपि अभावज्ञानस्य इन्द्रियकरणकत्वमस्तु। तदप्यसिद्धमेव। कुतः? उक्तोत्तरमेतत्। अस्य वस्तुतः प्रश्नस्य अवकाशो नासीत्। मया यदुक्तं तत् स्मर्यते स्म चेत् तार्किकाः एतादृशं प्रश्नं न कुर्वन्ति स्म। न खलु इन्द्रियदोषस्यादभावभ्रमकारणं योग्यताभ्रम एवात्र तत्कारणमितीरितम्। इन्द्रियदोषः अभावभ्रमकारणं न खलु भवति, योग्यताभ्रमः एव तत्कारणम् इति अस्माभिः ईरितं किल इति आशयः। ईरितम् इत्युक्ते उक्तं। न खलु इन्द्रियदोषस्यात् अभावभ्रमकारणं योग्यताभ्रम एव अत्र तत्कारणम् इति ईरितम्। इदं जातम्। इतः परम् अन्यदेकम् अनुमानं नैयायिकानां वर्तते। इदम् एकम् अनुमानम् उक्त्वा अद्य अहं समापयामि। अवशिष्टं भागं श्वः पश्यामः। एकम् अनुमानम् इतोपि अन्तिमम् अद्य अस्माभिः ज्ञातव्यम् अस्ति। यानि पुनः चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत् इत्यादि अनुमानानि, बहूनि अनुमानानि तार्किकग्रन्थेषु सन्ति। तेषु एकम् उपलक्षणविधया अत्र निरूपितं वर्तते। चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत्। इदानीं मनः सर्वज्ञानं प्रति साधारणकारणं किल। तर्हि मनसि अभावग्राहकत्वमस्ति वा? अस्ति। इन्द्रियत्वमस्ति वा? अस्ति। तर्हि यत्र यत्र इन्द्रियत्वं तत्र तत्र अभावग्राहकत्वम् इति व्याप्तिः मनसि मया गृहीता इति चिन्तयन्तु। तर्हि इदानीम् इन्द्रियत्वं चक्षुषि अपि अस्ति। तर्हि तेन हेतुना, इन्द्रियत्वेन हेतुना चक्षुषि अभावग्राहकत्वं मया अनुमातुं शक्यते इति अभिप्रायेण तार्किकाः एतादृशम् अनुमानप्रयोगं कुर्वन्ति। यानि पुनः चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत् इत्यादीनि अनुमानानि, तानि सर्वाणि अपि विरुद्धानि। किमर्थं विरुद्धानि इति पश्यामः। तानि सर्वाणि सम्बद्धस्यैव इन्द्रियस्य ग्राहकत्वात्, त्वमा अभावेन सम्बन्ध अनभ्युपगमात्, विशेषण विशेष्य भाव रूप संबंधस्य च संबंधांतरपूर्वकत्व नियमात् विशेष विरुद्धानि। क्रमेण ज्ञातव्यम्। चक्षुः अभावग्राहकं तदैव स्यात् यदि चक्षुषः अभावेन सह सन्निकर्ष स्यात्। सन्निकृष्टं विद्यमानं गृह्णाति। विद्यमानं गृह्णाति इति केवलं न वक्तव्यं, विद्यमानं सन्निकृष्टं च गृह्णाति चक्षुः इति नियमः। तर्हि चक्षुषः अभावग्राहकत्वं वक्तव्यं चेत् चक्षुः अभावं गृह्णाति इति वक्तव्यं चेत् अभावेन सह चक्षुषः सन्निकर्षः अपेक्षितः किल। सन्निकर्षो नास्ति इत्युच्यते। सर्वाणि इन्द्रियाणि सम्बद्धम् एव गृह्णन्ति इति नियमः। अस्तु, अभावेन सह सम्बन्धः अस्तु इत्युक्ते नास्ति। अभावेन सह सम्बन्धः न अभ्युपगम्यते। भोः, विशेषण विशेष्य भाव सम्बन्धः वर्तते किल इति नैयायिकाः वदन्ति। घटाभाववत् भूतलं, घटाभावः विशेषणं, भूतलं विशेष्यं, घटाभावस्य भूतलेन सह विशेषण विशेष्य भावः सम्बन्धः अस्ति इति वदेयुः।
विशेषण विशेष्य अभाव रूप संबंधस्य च संबंधांतर पूर्वकत्व नियमात् इति इदं ज्ञातव्यम्। प्रमेय विशेषः अयं स्मर्तव्यः। विशेषण विशेष्य भाव संबंधः कुत्र इत्युक्ते यत्र अन्यः संबंधः अस्ति तत्रैव विशेषण विशेष्य भाव संबंधः भवितुम् अर्हति। उदाहरणं मया उच्यते घटवत् भूतलम्। घटः संयोग संबंधेन भूतले अस्ति। घटवत् भूतलम् इति प्रमात्मकं ज्ञानं भविष्यति। अतः घटस्य भूतलेन सह घटभूतलयोः कः सम्बन्धः इत्युक्ते यतः संयोगः वर्तते तस्मात् विशेषण विशेष्य भाव संबंधोऽपि वर्तते। नीलम् उत्पलम् इत्यत्रापि नैल्यस्य समवाय संबंधः उत्पले वर्तते। अतः नीलं नीलोत्पलयोः विशेषण विशेष्य भावो वर्तते। विशेषण विशेष्य भाव संबंधः तत्रैव अंगीकर्तव्यः यत्र संबंधान्तरं वर्तते। विशेषण विशेष्य भाव संबंधस्य संबंधान्तर पूर्वकत्वं वर्तते। इदानीं घटाभावस्य भूतलेन सह विशेषण विशेष्य भावस्य सन्निकर्षः इत्युक्ते तत्र कः सम्बन्धः इति वक्तव्यं। स्वरूप संबंधः इति नैयायिकाः वदन्ति घटाभावः स्वरूप संबंधेन भूतले वर्तते किन्तु स्वरूपस्य संबन्धत्वं नास्ति इति प्रमेय परिच्छेदे विस्तरेण निरूपणं भविष्यति। इदं मनसि निधाय अत्र उच्यते अयं विरुद्धो हेतुः इति। इन्द्रियत्वेन अभावग्राहकत्वं न अनुमातुं शक्यते इति स्थितिः। पश्यन्तु पंक्तिं पठामि। यानि पुनः चक्षुः अभावग्राहकम् इन्द्रियत्वात् मनोवत् इत्यादीनि अनुमानानि तानि सर्वाणि संबन्धस्यैव इन्द्रियस्य ग्राहकत्वात् अभावेन संबंध अनभ्युपगमात् विशेषण विशेष्य भाव रूप संबंधस्य च संबंधांतर पूर्वकत्व नियमात् विशेष विरुद्धानि इति। इतोपि एतादृशेषु अनुमानेषु व्याप्यत्वा सिद्धिः इत्यपि दोषो वर्तते। स च कथं वर्तते इति श्वः कक्ष्यायां पश्यामः। श्वः इदं प्रकरणम् अवश्यं समाप्यते। श्वः मानमेयोदय कार्यशालायाः अन्तिमा कक्षा भविष्यति इति एतावदेव उक्त्वा विरमामि। प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते, अन्यथा ग्रुप् मध्ये पश्चात् प्रष्टुं शक्यन्ते। तर्हि समापयामः वा आचार्याः? आचार्य मतपाथोधौ बालानपि निनीशतां भीमतां कोऽपि गोपालपोतः पोत इवास्तु नः।